इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम्। समूढमस्य पागुंसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः। ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमम् पदगुम् सदा पश्यन्ति सूरजः। दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागुंसः समिन्धते। विष्णोर्यत्परमम् पदम्।